श्री सत्यनारायण व्रत कथा। तत्रैव गंगा यमुना च वेणी गोदावरी सिंधु सरस्वती च सर्वाणि तीर्थानि वसन्ति तत्र यत्रा जीवतो दशा दारक कथा प्रसंगक। अर्थ प्रथमो अध्याय। एकदा मुनयः सर्वे सर्वलोके हिते रता सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुर्मनोरमां। तदन्तरे महातेजा व्यासशिष्यो महायशः सूत शिष्यगणे युक्ति समायतो हरिं स्मरन् तमायान्तं समालोक्य सूतं शास्त्रार्थपारगं नेमु सर्वे समुत्थाय शौनकध्यास्तपोधाना। सोऽपि तान् सहसा भक्त्या मुनीन् परं वैष्णवान् ननाम दण्डवद् भूभो सर्वधर्मविदाम्बरः वराशने महाबुद्धिस्त्रैर्थमुनिसत्तममे उवाच सदसो मध्ये सर्वे शिष्यगणैर्वृतः तत्रोपविष्टं च तं सूतं सौनको मुनिसत्तमं वृद्धाञ्जलिं लिलिरिमां वाचमुवाच विनयान्विते महर्षे सूते सर्वज्ञे कलिकाले समागते केनोपायेन भगवान् हरिभक्ति भर्वे निर्मनान्। कलो सर्वे भविष्यन्ति कर्मप्रायणः वेदविद्या विनाश्च तेषां श्रेयः कथं भवेत्। कलावन्गतः प्राणः लोकाः स्वल्पायुस्तथा निर्धनाश्च भविष्यन्ति नानापीडिता परपीडिता। प्रयासशान्त्यं सुकृतं शास्त्रेषु प्रथितं द्विज तस्मात् के अपि करिष्यन्ति कलो न सुकृतं जनः। सुकृतेषु विनिष्टेषु प्रवते पापकर्माणि सर्वासां प्रलयं सर्वे गमिष्यन्ति दुराशयाः। स्वल्पश्रम अल्पवित्तैर्ल अल्पकालश्च सत्तमं यथा भवनेम हत्म पुण्यं ततः कथं सूतः नः। यस्योपदेशतः पुण्यं पापं वा कुरुते जना स तदभागी भवेन्मत्यः इति शास्त्रेषु निर्णयः। पुण्योपदेशी सदयः कैतवश्च विवर्जितः अपापी च विरोधी च चत्वारः केशवोपमा। ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हस्ति अस्मै प्रसन्न इव नेक्षते। ज्ञानरत्नश्च प्रसन्तोस्कृनरः स गेयः सुमते नूनं नररूपधारहो हरिव्रतेन तप्ता किं वा प्राप्ते वाञ्छितं फलम्। सर्वतक्षुतो भिक्षामि कथयस्य महामते त्वमेव मुनिशार्दूल वेदाङ्गपुराङ्गः त्वदीरिते न हि क्वक्त्यान्यो यत् अस्त्वं व्यासशिक्षितः। धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणिः यतः समस्तलोकानां हितमिच्छसि सर्वदा। शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते। नारदेन नैव मुक्तः सन् भगवान् कमलापतिः सुरर्ष्यः यथैवाह तक्षुन्ध्वन् समाहिता इति स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथा प्रथमो अध्यायः। द्वितीयो अध्याय। एकदा नारदो योगी परानुग्रह कांगक्ष्य पर्यटन विविधान् लोकान् मर्त्य लोकामुपागतः। तत्र दृष्ट्वा जना सर्वे नानाक्लेशम्भिता नानायोनि समुत्पन्ना क्लेश्यन्ते पापकर्मभिः। केनोपायेन चैतेषां दुःखनाशो भवेत् ध्रुवम् इति सचिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमालाविभूषितं दृष्ट्वा त्वं देवदेवेशं स्तुतं सुपचकर्मणे। नमस्ते वाङ्मनो अतीतरूपयानश्च शक्तये आदि मध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामाधिभूताय भक्तानामार्तिनाशिने। श्रुत्वा श्रोतं ततो विष्णुर्नारदं प्रत्यभाषत किमर्थमागतो असि त्वं किं ते मनसि वर्तते
कथस्य महाभाग तत्सर्वं कथयामि ते। मृत्यलोके जना सर्वे नानाशोकसंविदा नानायोनिसमुत्पन्ना पच्यते पापकर्मिभिः। तत्कथं समन्यथात् लघुपायेन द्वदु श्रोतुमिच्छामि तत् सर्वकुकृपाशस्ति। यदि ते मयि साधु पृष्टं त्वया वत्सलोकानुग्रहकाङ्क्षा यत्कृत्वा मुच्येत मोहात् तच्छृणुषु वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मर्त्ये च दुर्लभं तव स्नेहान् मया विप्रप्रकाश क्रियन्ते धुनाहं। सत्यनारायणस्येकं व्रतं साम्यविधानतः कृत्वा सद्य सुखं भक्त्वा व्रत मोक्षापानियुप्यात्। तच्छ्रुत्वा भगवत् द्वाक्यं नारदः पुनर्ब्रवीत् किं फलं किं विधानं च कृतं केन तद्व्रतं। तत्सर्वं विस्तारात् ब्रूहि कदा कार्यैः तद्व्रतं। दुःख शोक विनाशकं धन धान्य विवर्धनं सौभाग्य संततिकरं सर्वत्र विजयप्रदं। यस्मिन् कास्मिन् दिने मर्त्यो भक्ति श्रद्धा संवितः सत्यनारायणं देवं यक्षेत्यैव निशामुखे। बान्धवैर्ब्राह्मणश्च सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सम्पादं भक्त्युत्तमं। रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकर्मम् अभावे शालीचूर्णं वा शर्करा च गुडं च तथा सम्पाद सर्वभक्ष्यामि चैकीकृत्य निवेदयेते। विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः श्राद्धे विप्रेय प्रतिपादयेते। प्रसादं भक्षेत् भक्त्या नृत्यवाद्यादिकं चरेत् ततस्तु स्वगृहं गच्छेत् सत्यनारायणं स्मरन्। एवं कृत्वा मनुष्याणां भक्षादिसिद्धिः भवेत् दुर्लभं। विशेषतः कलियुगे नान्योपायो अस्ति भूतले। कथामस्य प्रवक्ष्यामि कृतं येन पुरा मुने। श्रीस्कन्दपुराणे रेवाखण्डे द्वितीयोऽध्यायः। अथ तृतीयोऽध्याय। कश्चित् काशीपुरे दस्य आसीदुरिपो अतिनिर्धनः क्षुधातृष्णाकुलो भुक्त्वा नित्यं ब्रभावभूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपेण प्रपक्ष द्विजमादारात्। किमर्थं ब्रह्मसे विप्र महीं कृतस्नां सुखदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यातां। यदि रोचते ब्राह्मणो अतिदरिद्रो अहं भिक्षार्थो तु भ्रमे महीं। उपायं यानि जानसि कृपया कथत भरवो। सत्यनारायणो देवो वाक्चितार्थफलप्रदः तस्य त्वं द्विजाशार्दूल कृष्वत्तमुत्तम। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्य विप्रायाभ्यभाष्य यनन्ततः सत्यनारायणो वृद्ध अस्त्रैवान्त्रियत्। ततः प्रातः करिष्यामि व्रतं मनसि निश्चितम् इति सत्यन्ते विप्रो अशोचारात्रो निद्रां लब्धवान्। ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्ये इति संकल्प्य भिक्षार्थमगं द्विजः। तस्मिन् दिने विप्रं प्रचुरं द्रव्य प्राप्तवान्। तेनैव बन्धुभिः सार्धशतस्य व्रतमाचरत्। सर्वदुःखानि विनुर्मुक्तो सर्वसम्पत्संवितः बभूव। द्विजश्रेष्ठो व्रतस्यास्य प्रसादतः। ततः ब्रवीति काले च मासी मासी व्रतं कृतम्। एवं नारायणस्यदं व्रतं ज्ञात्वा द्विजोत्तमं शतानन्दब्राह्मणस्य कुटुम्बे सह पूजनं सर्वपाप विनुर्मुक्तो दुर्लभं मोक्षाप्नुयात्। व्रतं चेदं यदां विप्रां पृथिव्यां सञ्चरिष्यति तदैव सर्वदुःखस्य मनुष्य विनश्यति इति रेवाखण्डे श्रीसत्यनारायण व्रत कथायां तृतीयोऽध्यायः। अथ चतुर्थ अध्यायः। एवं नारायणोक्तं नारदाय महात्मने मया अपि कथितं विप्र किम्यन्ते कथयामि ते। ततो विप्राद व्रतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धा अस्माकं प्रजायते। शृणुध्वं मुनयः सर्वे तस्मात् येन के कृतं भुवि एकदा च द्विजवरौ
निजावृत्तानुरासारतः बन्धुभिः स्वजनस्मार्थ व्रतं कृतं समुद्यत एतस्मिन् काले तु काष्ठकृतः समागता बहिः काष्ठं च संस्थाप्य विप्रमन्दिरो ययो क्षुधिया पीडितात्मा च विप्रं दृष्ट्वा तथाविधम् प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया क्रियते कि फलामप्नोति विस्तारत्वते प्रभो सत्यनारायणेश्वरं व्रतं सर्वेक्षिप्तं प्रदं दुःखशोकविनाशिकं सर्वत्र विजयप्रदं यस्य प्रसादान् मे सर्वजनधानिधिकं महतं क्रियते तत् व्रतं सम्यक् वाञ्छितार्थफलप्रदं तत् अस्तद्वचनं श्रुत्वा काष्ठक्रेता हर्षितः पपो जलं प्रसादं च भुक्त्वा तनक्रम ययो सत्यनारायणं देवं चित्तनयं स्तमानसः काष्ठं विक्रायतो ग्रामे प्रापच्यते चाद्यं यदनं तेन सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति सचिन्त्य मनसा काष्ठे धृत्वां तु मस्तके जगाम नगरे रम्यधनिनां यत्र संस्थितः तद्दिने काष्ठमूल्यं तु द्विगुणं प्राप्तवानसौ ततः प्रसन्नहृदय सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकर्मं कृत्वा कैत्रे सम्पादं च गृहीत्वा गृहीमाया ययो ततो बन्नान् समूहाय चक्रार विधीनां व्रतम् तत्व्रतस्य प्रसादेन धनपुत्रान्वितो अभवत् इहलोके सुखं भुक्त्वा चान्ते सत्यपुरं ययो पुनरन्त्य प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाम् इति रेवाखण्डे सत्यनारायणकथा चतुर्थोऽध्याय अथ पश्चिमोऽध्याय आशीदुल्कामुखो नाम निरिप्तपतिर्बली नाम वरः जितेन्द्रिय सत्यवादी ययो देवालयं प्रति दिने दिने धनं दत्त्वा तो द्विज संतोषयत् भार्या तस्य प्रमुग्धा च सरोजवदना सती भद्रशिला नदीतीरे शतस्य व्रतमाचरत् एतस्मिन् तात्र साधुरेकः समागतः वाणिज्यार्थ बहुधनरकैः परिपूरितां नावं संस्थाप्य ततीरे जगाम स तटं प्रति दृष्ट्वा च व्रतीनं भूपं प्रपक्ष्य विनिवन्ति किमिदं कुरुषे राजन भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतरम् पूजनं क्रियते साधु विष्णोर्तुल तेजसः व्रतं च स्वजनस्मार्थ पुत्रार्वार्त्य वाप्ति काङ्क्षय प्रत्युवाच ततो नत्वा राजनं मधुरं वचः सर्वकथं ये राजनं व्रतमेत्तकरो मह्यं ममापि सन्तति नास्ति एतस्मना जीयते तुर्वं ततो निर्भरित वाणिज्यते सानन्दो गृहमागतः भार्याय कथितं सर्वव्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा ते सन्तति भवेत् अल्पकाले गते तस्या भार्या लीलावती सती भक्तियुक्तानन्दिता चिता अभवत् प्राणयना गर्भिणी सा भवतस्य भार्या सत्यप्रसादतः पूर्णे गर्भे ततो जाता बालिका जातिर्निर्मला दिने दिने वर्तमाना शुक्लपक्षे यथा शशि ततो वनिके कन्यकाया जातकर्म समाचरेत् नाम्ना कलावती चेति तं नामकरणं कृतं ततो लीलावती प्रां स्वामिनं मधुरं वच न करोसि किमर्थे वै पुरा संकल्पितव्रतं विवाहसमये हास्य करिष्यामि व्रतं प्रिये इति भार्या समाश्वास्य जगाम नगरं प्रति ततः कलावती कन्या बव्रीधे पितृष्मिने दृष्ट्वा कन्यां ततः साधुरनगरे सखीभिः सह मन्त्रित्वा द्रुतं प्रेषयामास धर्मविद विवाहार्थ च कन्याया वरं श्रेष्ठं विचारये तेनाज्ञापश्च दूतोऽशो काञ्चनं नगरं ययो तस्मादेकं वाणिकपुत्रं समादाय गतो हि स दृष्ट्वा तु सुन्दरं बालं वाणिकपुत्रं गुणान्वित ज्ञातिर्भिः बन्धुर्विस्मार्थ परितुष्टेन चेतसा दत्तवान् साधुराय हुई कन्यां तस्मै विधानत ततो भाग्यवशान्तेन विस्मृतं व्रतमुत्तम विवाहसमये तस्यास्तनेन रुष्टो अभवत् प्रभु ततः काले नियतो निजकर्मन् विशारदः वाणिक्यकाङ्क्षय शीघ्रं
जामार्ति शहितो वनिक रत्नाशारपूरे रम्ये गत्वा सिन्धु समीप्त वाणिज्यं करोत् साधुर्ज मात्रा श्रीमता श यदस्मिने काले तु सत्यनारायणः प्रभु भ्रष्ट प्रतिज्ञा आमलोक्य शामप तस्मै प्रदत्तवान् दारुणं कठिनं चास्य महादुःखं भविष्यन्ति तस्मिन् दिने राज्ञो धनमादाय तस्करः तेन वर्त्मना यथा पृष्ठदेशं विलोक्येन स्वपश्चात् द्वाकं कान्दित्वं दृष्ट्वा भीतेन ते चेतसा धनं संस्थाप्य तत्र शौचुतु शीघ्रं लक्षितं ततो दूता समायतो यन्त्रांश्च जनो वणिकः दृष्ट्वा निरुपधनं तत्र द्रुतं बन्धुवा वाणिकशुक्तो हर्षयुक्ता धावमाना ऊर्जूर्निरुपशमीप्ता तस्करो दौद समानितो विलोक्य याज्ञप्ये प्रभो तेनाज्ञ सप्तम अस्ततः शीघ्रं दृष्ट्वा बन्धुवा तु दाभुवो अस्थाप्य पयामुशुरेश्वासु कारागारे विचारतः मया यया सत्यदेवस्य न श्रुतं न तयो वर्चः ततस्तोद्योनं यच गृहीतं चन्द्रकेतूनां तक्षापाक्षे तर्यो गृहे भार्या चैवादिते दुःखिता चौरेण प्रेहतं सर्वगृहे यच स्थितं धनम् आदि व्याधि समायुक्ता क्षुधि पाशा समाकुला अनिश्चिन्तापरा भूत्वा ब्रभाव च गृहे गृहे एवं कलावती कन्या ब्रभां प्रतिवासरम् एकस्मिन् दिवसे रात्रौ क्षुधाव्रत द्विजमन्दिरं गत्वा पश्यत् व्रतं तत्र सत्यनारायणश्च उपवेश्य कथां श्रुत्वा वरं प्रार्थिविवाक्षितं प्रसादभक्षणं कृत्वा ययो रात्रौ गृहं प्रति ततो लीलावती कन्यां भरतस्यामाश तां वृषं पुत्री रात्रौ स्थिता कुत्र किन्ते मनसि व्रतते कन्या कलावती प्राहं मान्तरं प्रति सत्वरं द्विजालय वृतं मातृदृष्ट्वा वाक्षितं सिद्ध्यमं तच्छ्रुत्वा कान्ये काव्यवाक्यं व्रतं कृतं समुद्यत सामुदा तु वाणिज्यभार्या सत्यनारायणश्च व्रतं चक्रे शैव साध्वी बन्धुभिः स्वजनैश्च भर्तृजमातारो क्षिप्र माघक्षिक्तां निजाश्रमम् इति दिव्यं वरं ब्रवे सत्यदेवं पुनः पुनः अपराधं च मे भर्तृजामातु क्षन्तु महर्षि व्रतेनानेन संतुष्ट सत्यनारायण प्रभु दर्शयामास स्वप्नं हि चक्र चन्द्रकेतुं निरुपत्तं वाणिजो मोचयत् प्रार्थबन्धिनो निरीक्षतं देयं धनं च तत्सर्वं गृहीतं यत्त्वा आयानयो नो चेत्त्वां नाशयिष्यामि स राजा धन्यपुत्रकम् एवमाभाष्य राजनं ध्यानगम्यो तत् प्रभु भवत् प्रभु ततः प्रभातसमये उपवेश्य क्षमा मध्ये प्राह मन्त्रीजनं प्रति पृथो महाजनो शीघ्रं मोचयत् द्वौ वाणिकशुक्तौ इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनो शमानीय निरुपस्याग्रे प्राहुहस्ते बन्यान्विन्त अनिनिन्तो तो पाणिकपुत्रो मुक्तो निकटबन्धनात् ततो महाजनो निरित्वा चन्द्रकेतुं निरुपोत्तं स्मरान्तो पूर्ववृत्तान्तं नोचूतो भर्यविह्वलो राजा वाणिकशुक्तो वीक्ष्य वचः प्रोवाच सादरं दैवात् प्राप्तं दुःखमिदानीं नास्ति ते भयम् इत्थं सम्मान्य बहुधा क्षौरकर्मान्ध्यकारयत् वस्त्राङ्गलङ्घ्रं तत्त्वा परितोष्य निरुपस्थो पुरस्कृत्य वाणिकपुत्रो वशास्तोष्यते पुरानीतं च यदं द्रव्यं द्विगुणीकृत्य दत्तवानं प्रोवाच तौ ततो राजा गच्छ साधो निजाश्रमं राजनं प्रणिपत्याः गन्तव्यं त्वत्प्रसादतः इक्त्वा तो महावैश्यो जगमुतः स्वगृहं प्रति। श्रीरेवाखण्डे सत्यनारायण व्रत कथा पंचमो अध्यायः। अथ षष्ठो अध्याय।
पूजां तु कृतवान् सा धर्ममङ्गलाचरं पूर्विकां ब्राह्मणभ्यो धनं दत्त्वा तदा तु नगरं ययो कियदूरे गते साधो सत्यनारायण प्रभु जिज्ञासां कृतवान् साधो किमस्ति तैव न स्थितितां ततो महाजनो मत्तो हेलिया च प्रहस्य वै कथं पृच्छासि वो दण्डिनं मुद्रां नेतां किमिच्छसि लतापत्रादिकं चैव वर्तते तर्नो मम निष्ठुरं त्वच श्रुत्वा सत्यं भवतु ते वच एव मुक्त्वा गतः शीघ्रं दण्डी तस्य समीप्त कियदूरं ततो गत्वा स्थित्य सिन्धुसमीप्त गते दण्डिनी साधुश्च कृत्यनिरतिक्रियस्तथा उत्थितां तरणीं दृष्ट्वा विस्मयं परमं ययो दृष्ट्वा लतादिकं तत्र मूर्छितो नियपतत भुवि लब्धसंज्ञो वाणिक्यपुत्रो भृशं चिन्तापरो अभवत् तदा तु दुराहितो कान्तो वचनं चेदं ब्रवी किमर्थ क्रियन्ते शोकशापो दत्तश्च दण्डिना शक्यते तेन सर्वैः कर्तुं चात्र न संशय अस्त्रं यामो वाणिज्यतार्थो भविष्यति जमातुर्वर्चनं श्रुत्वा तत्काशं गतस्तदा दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरं क्षमस्व चापराधं मे बन्धुक्त तव सन्धिनो एवं पुनः पुनरत्वा महाशोककुलो अभवत् प्रोवाच वञ्जनं दण्डी बिलपन्तं विलोक्य च मां रोधि शृणु मे वाक्यं मम पूजा बहिर्मुखः मिमक्ष्या च दुर्वधे लब्धं दुःखं मुहुर्मुहुः ततक्षुवा भगद्वाक्यम् स्तुतिं कर्तुं समुद्यत त्वन्माया मोहिता सर्वे ब्राह्मणास्त्रादि देवो कषः न जानन्ति गुणं रूपं ततश्चामेदं प्रभो मूढोऽहं त्वां कथं जाने मोहितास्त्व मया यया प्रसिद्धे पूजयिष्यामि यथा विभव विस्तरे पुरावित्तं च सर्वैः त्राहि मां शारणागतं श्रुत्वा भक्तियुक्तं वाक्यं परितुष्टो जनार्दनः वरक्ष वाक्षितं दत्त्वा तत्रैवान्धते हरि ततो नाव्या समागृह्य दृष्ट्वा वित्तप्रपूरितां कृपया सत्यदेवस्य शपलं वाक्षितं मम इत्युक्त्वा स्वजनैः सार्धपूजनां कृत्वा यथाविधि हर्षेण सोऽभवत् पूर्ण सत्यदेव प्रसादतः नावं सञ्जोय यत्नेन स्वदेशगमनं कृतं ततो यामान्तरं प्रहपश्य रत्नपुरीं मम दूतं च प्रेष्यमाश निजीवतस्य रक्षणं स्वदूतो नगरं गत्वा साधोर्भार्या विलोक्य च प्रोवाच वाञ्छितं वाक्यं नात्वा वृद्धाञ्जलि अस्तथा निकटे नगरविषये जमारात्र सहितो वणिक आगतो बन्धुश्च वितैश्च बहुभिर्युते श्रुत्वा दूतमुखाद्वाक्यं महर्षपार्वती सती सत्यपूजां तथा कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गता सापि पति प्रति तेन रुष्टो सत्यदेवो भ्रार्ते तरणीं च तथा संहृत्य च धनश्च साधुर्जले तन्नाव मज्जयति ततः कलावती कन्या न विलोक्य निजं पतिं शोकेन महता युक्ता रुदता चाप्त भुवि दृष्ट्वा तथा विद्यां कन्यां विधवा बहु दुःखितां भीतेन मनसा प्राह किमश्चिरमिदं भवे चिन्तयमानश्च ते सर्वे बहु बुस्ता विहारिका ततो लीलावती कन्या दृष्ट्वा च विहलाभवत् बिललापातीति दुःखेन भ्रातृतां चैद्रं ब्रवीत् इदानीं नौक्या शारदीय कथं सो भूदललक्षितः न जाने केन देवेन हेलिया चैव तत्कृशं सत्यदेवस्य महामत्यं ज्ञातुं वा केन शक्यते इत्युक्त्वा बिललापैवं ततश्च स्वजनैश्च ततो लीलावती कन्यां क्रोडे कृत्वा रुद्रोः ततः कलावती कन्या नष्टे स्वामिनः दुःखिता गृहीत्वा पादुकां तस्यानुगुणं च मनोदधे कन्या याश्चरितं दृष्ट्वा समाधर्ते सज्जनो वणिकः अतिशोकेन सन्त
संतप्त चिंता मायास धर्मभीत हतो वा सत्यदेवेन भ्रांत्रो अहम सत्या माया यया सत्यपूजां करिष्यामि यथा विवौ विस्तरे इति शर्वान् सामूहाय कथयित्वा मनोरथं नत्वा च दण्डवत् भूमौ सत्यदेवं पुनः पुनः तत् स्तुतः सत्यदेवो दीनानां परिपालक प्रोवाच वचनं चैत्यकृपया भक्तवत्सलः त्यक्त्वा प्रसादं ते कन्यापति दृष्टुं समागत अतो दृष्टो भव तस्य कन्यकाया पतिध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा चायति चेत् पुनः लब्धवर्धी सूता साधो भविष्यति न संशयः कन्याद्वातकं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रवेव गृहं गत्वा प्रसादं च ब्रुवोच सा तत्पश्चात् पुनरागत्य सा ददर्श निजं पतिं ततः कलावती तुष्टा जगाद पितरं प्रति इदानीं तु गृहं यनि विलम्बं कुरुषे कथं तच्छ्रुत्वा कन्या काव्यवाक्यं सन्तुष्टो बोधिनि सूक्तं धनैर्बन्धुश्च स्मरार्थ जगाम निजमन्दिरं मासी च चक्रान्तो पूजां कृत्वा यथाविधि इलोके सुखं भुक्त्वा यान्ते सत्यपुरं ययो अत्नाश्च प्रवक्ष्यामि श्रीणोध्वं मुनिसत्तमाम् इति रेवाखण्डे सत्यनारायणव्रतकथा 6 अध्यायः 7मो अध्यायः आसीत् तुङ्गध्वजो राजा प्रजापालन तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखं वाप स एकदा स्ववनं गत्वा हत्वा बहुविधीनां पशून् आगत्य वटमूलं च दृष्ट्वा सतस्य पूजनं गोपा कुर्वन्ति सन्तुष्टा भक्तियुक्ता शम्बान्धवा राजा दृष्ट्वा तु दर्पेण गतो नानानामः ततो गोपगणाः सर्वे प्रसादं निरपसान्दितो संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेप्सिप्तं प्रसादजलं परित्यज्य राजा दुःखं वाप स तस्य पुत्रशतं नष्टं धनधान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अस्त्रैव गच्छामि यत्र देवस्य पूजनम् इति सचिन्ते मनसा ययो गोपालसानिन्दो ततो अशो सत्यदेवस्य पूजां गोपगणः भक्तिश्रद्धान्वितो भूत्वा चकार विधिना निरीपः सत्यदेव प्रसादेन धनपुत्रान्वितो अभवत् इहलोके सुखां भुक्त्वा पश्चात्ते सत्यपुरं ययो य इदं कुर्वते सत्यव्रतं परं दुर्लभं शृणोति च कथां पुण्यां भक्तियुक्ता प्रदां धनधान्यादिकं तस्य भवेत् प्रसादतः दरिद्रो लभते वित्तं वृद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेव न संशयः इप्तिशस्तश्च फलं भुक्त्वा चान्ते सत्यपुरं प्रजेत् इति व कथितं विप्रा सत्यनारायणव्रतं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं त्वमेव हि सत्यनारायणं वैरुचित्रं सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेशासीमि पप्सिति सत्प्रदः भविष्यति कलो विष्णु सत्यरूपी सनातनः य इदं पठते नित्यं शृणोति मुनिसत्तमाः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः इति रेवाखण्डे सत्यनारायण व्रतकथा 7मो अध्याय। श्री सत्यनारायण की जय।